असिनानि केचित केचित केचित् खट्वाङ्गताडिताः जग्मुर्विनाशमसुरा दन्ताग्राभिहतास्तथा क्षणेन तद्बलम् सर्वमसुराणान्निपातितम् दृष्ट्वा चण्डोऽभिदुद्राव ताङ्कालीमतिभीषणाम् शरवर्षैर्महाभीमैर्भीमाक्षीन् तां महासुरः छादयामास चक्रैश्च मुण्डः क्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विषमानानि तन्मुखम् बभुर्यथार्कबिम्बानि सुबहूनि घनोदरम् ततो जहासातिरुषा काली करालवदना। दुर्दर्शदशनोज्ज्वलाम् उत्थाय च महासिंहम् देवी चण्डमधावत गृहीत्वा चास्य केशेषु शिरस्तेनासिनाच्छिनत् अथ मुण्डोऽभ्यधावत् दृष्ट्वा चण्डन् निपातितम् तमप्यपातयद्भूमौ सा खड्गाभिहतम् मृषा हतशेषम् ततः सैन्यम् दृष्ट्वा चण्डन्निपातितम् मुण्डम् च सुमहावीर्यम् दिशो भेजे भयातुरम् शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च मिश्रमभेत्य चण्डिकाम् मया तवात्रोपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भन् निशुम्भम् च हनिष्यसि ऋषिरुवाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाचकालीम् कल्याणी ललितञ्चण्डिकावचः यस्माच्चण्डम् च मुण्डम् च गृहीत्वा त्वमुपागताम् चामुण्डेति ततो लोके ख्याता देवि भविष्यसि इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे श्रीदेवीमाहात्म्ये चण्डमुण्डवधो नाम सप्तमोऽध्यायः